एतत् भवति इत्युक्ते अज्ञाननिवृत्त्यर्थं ज्ञानमेव कारणं न तु अन्यत् कारणम् अस्ति इति सिद्धः अस्ति। अतः एकः सिद्धान्तः अद्वैतिनां प्रोक्तः अस्ति। का ते सिद्धान्तः इत्युक्ते मोक्षस्वरूपः अज्ञाननिवृत्ति एव भवति इति। अतः मोक्षाय ज्ञानम् एव कारणं न तु कर्मसहितज्ञानम् इति अत्र उक्तं। किन्तु कश्चन ज्ञानकर्मसमुच्चयवादिनः वदन्ति कर्मसहितज्ञानम् एव मोक्षाय कारणं भवति इति। यदि वयम् एतत् मतं स्वीकुर्मः चेत् पूर्वं वयम् एतत् प्रमेयम् उक्तमस्ति, तत् विरुद्धं भवति एतत् ज्ञानकर्मसमुच्चयवादिनः मतम्। अतः ज्ञानकर्मसमुच्चयवादस्य मतं निराकर्तव्यम् इति स्थितिः लब्धा अस्ति। अतः ज्ञानकर्मसमुच्चयवादिनः निराकर्तव्यम् इति स्थितिः लब्धा अस्ति। ते वदन्ति भगवद्गीतायाम् अपि कश्चन स्थले ज्ञानकर्मसमुच्चयः प्रोक्तः अस्ति इति। भगवद्गीतायाः तात्पर्यमपि तदेव भवति इति ते वदन्ति। अतः भाष्यकारेण अनुपपत्तिचतुष्टयम् इति द्वारा तत् खण्डनं कृतम् अस्ति। भगवद्गीतायां कश्चन श्लोकाः भवन्ति। का ते इत्युक्ते कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूः मा ते सङ्गोऽस्त्वकर्मणि। अत्र अस्ति ज्ञान उपदेशप्रकरणं। किमर्थम् इत्युक्ते अत्र ज्ञानप्रकरणमस्ति प्रचलति। भगवद्गीतायां पूर्वं ज्ञानप्रकरणम् अस्ति, किन्तु अत्र भगवान् अर्जुनं प्रति कर्मणि प्रेरयति। अतः विरुद्धः अस्ति, कान्ट्रडिक्षन् अस्ति। अत्र ज्ञानप्रकरणं प्रचलति, किन्तु भगवान् कर्मणि प्रेरयति। अतः ज्ञानकर्मसमुच्चयवादिनः वदन्ति भगवान् एव अर्जुनं प्रेरयति। अत्र ज्ञानप्रकरणमस्ति इत्युक्ते किमित्युक्ते किन्तु अत्र ज्ञानप्रकरणं प्रचलति इति कारणेन सः समुच्चयः भवितुम् अर्हति। ज्ञानकर्मभ्यां मोक्षो भवति इति प्रतिपादनाय वाक्यमस्ति। तथा अपेक्षितं ज्ञानकर्मसमुच्चयः मोक्षस्य कारणं तथा नास्ति। तदा अनेवरीत्या ज्ञानप्रकरणे ज्ञानस्य अवश्यापेक्षत्वं भूत्वा कर्मणश्च अवैत्यत्वं यत्त्वं वदति, तर्हि ज्ञानकर्मसमुच्चयः साधु। अतः ज्ञानकर्मसमुच्चयवादिनः वदन्ति भगवद्गीतायाः तात्पर्यम् एतदेव अस्ति, ज्ञानकर्मसमुच्चयः इति। अतः वर्तते, अन्यत् उपनिषत्सु अपि वर्तते। ईशावास्य उपनिषदायां वर्तते, कश्चन उपनिषदायां
अतः तद् निराकर्तुं भाष्यकारेण अनुपपत्तिचतुष्टयम् उक्तं। अनुपपत्तिचतुष्टयम् इत्युक्ते प्रथमः अस्ति निष्ठाद्वयविभागचतुष्टयम् इति, द्वितीयम् अस्ति तृतीयाध्याय प्रश्नोपपत्तिः, तृतीयः अस्ति पंचमाध्याय अनुपपत्तिः इति, चतुर्थः अस्ति भगवतः प्रतिपादवचनम् इति, प्रतिवचनानुपपत्तिः इति। अधुना अहं प्रथम अनुपपत्ति पश्यामः। अत्र तदस्ति निष्ठाद्वयविभागप्रतिपत्तिः इति। तत्र भाष्यकारेण उक्तं कर्मनिष्ठा ज्ञाननिष्ठा इति निष्ठाद्वयं भवति इति। का कर्मनिष्ठा ज्ञाननिष्ठा एतद् द्वयम् अपि विलक्षणबुद्धिद्वयाश्रिता भवति इति। इत्युक्ते कर्मनिष्ठा योगबुद्ध्याश्रिता भवति, ज्ञाननिष्ठा सांख्यबुद्ध्याश्रिता भवति। योगबुद्धि नाम का इत्युक्ते आत्मनः कर्तृत्व भोक्तृत्व अनेकत्वादि ज्ञानम् एव योगबुद्धि इति उच्यते। का नाम सांख्यबुद्धि इत्युक्ते आत्मनः एकत्व अकर्तृत्व अभोक्तृत्वादि ज्ञानम् एव योगबुद्धि इति उच्यते। सांख्यबुद्धि इति उच्यते। अतः एतद् निष्ठाद्वयम् एकस्मिन् पुरुषे एकस्मिन् काले एव भवितुं न अर्हति इति कृत्वा भाष्यकारेण वदति एतद् निष्ठाद्वयोः विरोधः अस्ति इति। निष्ठाद्वयोः विरोधः कारणेन एतद् भवितुं न अर्हति। ज्ञानकर्मसमुच्चयः भगवद्गीतायाः तात्पर्यमिति, स एव मोक्षाय कारणं भवितुम् इति न अर्हति इति स निरूपयति। द्वितीयः अनुपपत्तिः अस्ति तृतीयाध्याय प्रश्नोपपत्तिः। अत्र प्रश्नानुपपत्तिः तत्र अर्जुनः प्रश्नं पृच्छति भगवान् प्रति, जायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, तत्किं कर्मणि घोरे मां नियोजयसि केशव इति। अत्र तस्य अर्थः का इत्युक्ते अर्जुनः यः प्रश्नः पृच्छति पूर्वः वयं पश्यामः का इति एकत्वपुरुषानुष्ठेय असम्भवात् यः ज्ञानम् अस्ति कारणेन अर्जुनं यः प्रश्नं पृच्छति भगवान् प्रति। अतः का प्रतीतिः भवति इत्युक्ते अर्जुनः कृते एतद् ज्ञानं पूर्वमेव अस्ति इत्युक्ते भगवान् एतद् पूर्वमेव उपदिष्टा अस्ति। भगवता एतद् यदेव विद्यया करोति, विद्या नाम ज्ञानसहितं करोति इत्यनेन कर्म, ज्ञानकर्मसमुच्चयः श्रुत्या उक्तः अस्ति। भगवद्गीता स्मृतिः श्रुत्युक्तस्य ज्ञानकर्मसमुच्चयस्य विरोधः गीतायां क्रियते चेत् कस्य प्राबल्यम्? अत्र कर्म सहकारित्वेन उक्तमस्ति, न तु प्रधानत्वेन। ज्ञानमेव साक्षात् पश्यामश्चेत् विद्यायाः एव अङ्गत्वं कर्म भवति। अतः अर्धवृत्तिप्रमाणेन वयं ज्ञातुं शक्नुमः ज्ञानकर्मसमुच्चयोः एकपुरुषेण एकस्मिन् काले भवितुं न अर्हति इति।
तृतीयानुपपत्तिः अस्ति पञ्चमाध्यायस्य प्रश्नानुपपत्तिः इति। अत्र